नमस्काराः बन्धवः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे भवतां समेषां श्रोतृवर्गाणां स्वागतं वर्तते। विगते पाठे मृचु म्लुचु गत्यर्थाः इति यावत् धातवः निरूपिताः, तेषां प्रतिलकारं रूपाणि दर्शितानि। अद्य ततः अग्रे ग्रुचु ग्लुचु कुजु खुजु स्तेयकरणे इत्यारभ्य धातूनां रूपाणि निगद्यन्ते। तत्र प्रथमः धातुः वर्तते ग्रुच धातुः, उदित वर्तते। एते सर्वे धातवः उदिताः सन्ति। पूर्वम् अपि उक्ताः धातवः उदिताः। ग्रुचु ग्लुचु कुजु खुजु एते सर्वे उदिताः सन्ति। एतेषां धातूनां क्रमशः एकैकस्य धातोः रूपाणि उच्यन्ते। प्रथमं ग्रुच धातोः लटि लघुपदत्वात् उपधागुणे ग्रोचति ग्रोचतः ग्रोचन्ति, ग्रोचसि ग्रोचतः ग्रोचतः, ग्रोचामि ग्रोचावः ग्रोचामः। लिटि ग्रुच इत्यस्य द्वित्वे पूर्वस्य अभ्यास संज्ञायां हलादिशेषे गु ग्रुच अ इत्यत्र अभ्यासे गकारस्य कुहोश्चुः इति चुत्वे जकारे जकारस्य अभ्यासे चर्च इति जस्त्वे जकारे जुग्रोच उपधागुणे जुग्रोच जुग्रुचतुः जुग्रुचुः जुग्रोचिथ जुग्रुचतुः जुग्रुच जुग्रोच जुग्रुचिव जुग्रुचिम इति रूपाणि। लुटि ग्रोचिता, लृटि ग्रोचिष्यति, लोटि ग्रोचतु, लङि अग्रोचत, विधिलिङि ग्रोचेत, आशीर्लिङि ग्रुच्यात्। यासुटाकित्वात् गुणो न भवति। लुङि अग्रोचीत, लृङि अग्रोचिष्यात्। एवं ग्लुच धातोः रूपाणि लटि ग्लोचति, लिटि जुग्लोच जुग्लुचतुः जुग्लुचुः, लुटि ग्लोचिता, लृटि ग्लोचिष्यति, लोटि ग्लोचतु, लङि अग्लोचत्, विधिलिङि ग्लोचेत, आशीर्लिङि ग्लुच्यात्, लुङि अग्लोचीत, लृङि अग्लोचिष्यात्। कुजु धातुः वर्तते उदित लघुपदः, लघुपदत्वात् उपधागुणः। लटि कोजति, लिटि चुकोज चुकुजतुः चुकुजुः, लुटि कोजिता, लिटि कोजिष्यति, लोटि कोजतु, लङि अकोजत्, विधिलिङि कोजेत, आशीर्लिङि कुज्यात्, लुङि अकोजित, लृङि अकोजिष्यात्। अग्रे खुज धातुः अस्ति लटि खोजति, खोजता है हिंदी भाषायां, अन्वेषणे अर्थे वर्तते। स्तेयकरणं धातोः अर्थः अस्ति। स्तेयकरणे खोजनम् आवश्यकं भवति। खोजनं विना कथं स्तेयकरणं। प्रथमं खोजति, अनन्तरं स्तेयकरणं करोति, चोरयति। खोजति लटि, लिटि चुखोज चुकुजतुः चुकुजुः, लुटि खोजिता, लृटि खोजिष्यति, लोटि खोजतुः। चौराः वदन्ति परस्परं खोज खोज झटिति खोज। लङि अखोजत्, विधिलिङि खोजेत, आशीर्लिङि खुज्यात्, लुङि
अखोजी लृङि अखोजिष्यात्। जुग्रोच ग्रोच धातु लिटि रूपम उक्तम अग्रे किमस्ति अग्रुचत्। अग्रुचत् इति लुङि रूपद्वयं भवति। जिरि स्तंभु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुञ्चुष्विभ्यश्च। ग्लुच धातुः ग्लुञ्च धातोश्च। ग्रुच धातुः ग्लुच धातुः ग्लुञ्च धातोश्च। एतेषां त्रयाणां धातूनां लुङि रूपद्वयं भवति विकल्पेन अङ्गादेशात्। अङ्गिपक्षे ग्रुच धातोः अग्रुचत्, अङ्गभावे षिजादेशे अग्रुचित्। एवमेव ग्लुच धातोः अङ्गादेशे अग्लुचत्, अङ्गादेशाभावे षिचि अग्लुचित्। एवमेव अग्रे आयाति ग्लुञ्च धातुः, तस्यापि लुङि रूपद्वयं भविष्यति। कुज खुज अनयोस्तु एकैकं रूपम् अकोजित् अखोजित्। ग्रुच ग्लुच अनयोः धातुवोः रूपद्वयं लुङि अग्रुचत् अग्रोचित्। ग्लुच धातोः अग्लुचत् अग्लोचित्। कुज खुज अनयोस्तु अङ्गादेशो नास्ति, अतः एकैकं रूपम् अकोजित् अखोजित्। अग्रे कथ्यमानस्य ग्लुञ्च धातोः अपि रूपद्वयं भविष्यति। तत् सद्यः एव वक्ष्यते। ग्लुञ्च षष्ज गतौ गत्यर्थकौ एतौ धातु वर्तेते। ग्लुञ्च धातुः नकारोपधः अस्ति। षष्ज धातुः शोपदेशः अस्ति। धात्वादेशः सः इति मूर्धन्यस्य षकारस्य दन्त्यादेशो भवति। प्रथमं ग्लुञ्च धातोः रूपम् उच्यते, अनन्तरं षष्ज धातोः। ग्लुञ्च धातोः लटि ग्लुञ्चति, लिटि जुग्लुञ्च, लुटि ग्लुञ्चिता, लृटि ग्लुञ्चिष्यति, लोटि ग्लुञ्चतु, लङि अग्लुञ्चत्, विधिलिङि ग्लुञ्चेत्। आशीर्लिङि नकारस्य अनिदिताम् इति लोपे उपधायां श्रूयमाणः यकारः नकारस्थानिको वर्तते। नकारजावनुस्वार पंचमौ झलि धातुषु इति अभियुक्तोक्तिः वर्तते। धातुषु झलि परतः यः अनुस्वारः दृश्यते, यश्च पंचमः वर्णः नकारः यकारः इत्यादि दृश्यते, सः वस्तुतः नकारस्थानिकः, नकारस्य अनुस्वारे परसवर्णे कृते। अतएव ग्लुञ्च इत्यत्र यः उपधायां यकारः सः नकारस्थानिकः अस्ति। तस्य अनुस्वारे परसवर्णे यकारः संजातः अस्ति। अनुस्वार परसवर्णयोः असिद्धत्वात् पूर्वत्र सिद्धम् इत्यनेन अनुस्वार परसवर्णौ त्रिपादिस्थौ तौ शपाद सप्ताध्यायी नकार लोपम प्रति असिद्धौ वर्तेते। अतः नकार दृष्ट्या नकारस्य लोपो भवति। लोपे कृते रूपं भवति ग्लुच्यात्। आशीर्लिङि लुङि जिरि स्तंभु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुञ्चुष्वेभ्यश्च इत्यनेन चलेः स्थाने विकल्पेन अङ्गादेशे अङ्गिपक्षे अङ्गिपरतः ग्लुञ्च इत्यस्य नकारस्य उपधाभूतस्य लोपो भवति। लोपे कृते रूपं भवति अग्लुचत्। लुङि अङ्गादेश पक्षे अङ्गहङ्गित्वात् तस्मिन् परतः अनिदिताम् इति नकारस्य लोपे अग्लुचत् इति रूपं भवति। अङ्गादेशाभावे शिचि अग्लुञ्चेत् इति रूपं भवति। लृटि लृणि
नहीं, लृङि लृङि अग्लुञ्चिष्यात् इति रूपं भवति। अग्रे षष्ठ धातोः रूपं वक्तव्यं। तत्र उच्यते सस्य ष्टुत्वेन शः तस्य जष्ट्वेन जः। आदिः यः मूर्धन्यः षकारः तस्य तु धात्वादेः शः सः इति दन्त्यादेशो जातः। मध्ये यः सकारः दन्त्यः वर्तते तस्य जकारे परे स्तोः श्चुः इति श्चुत्वेन तालव्यः यः आदेशः सः भवति। दन्त्यस्य स्थाने तालव्यः षकारः भवति। आदिः सकारः दन्त्यः संजातः धात्वादेः शः सः इत्यनेन। मध्ये यः सकारः दन्त्यः आसीत् तस्य श्चुत्वेन तालव्यः षकारः संजातः। अतस्य तालव्यस्य षकारस्य किं भवति? किं भवति? झलां झष झषि। झष परः अस्ति जकारः, तस्मिन् परे झल अस्ति अयं तालव्यः षकारः। तस्य षकारस्य जस्त्वं भवति। आन्तरतम्यात् तालव्यस्य षकारस्य तालव्यः जकारः। स्थानिक षकारः तालव्यः, अतः तस्य आदेशोऽपि आन्तरतम्यात् स्थानकृतात् आन्तर्यात् तालव्यः एव जकारः भवति। जषि जकारः एव तालव्यः अस्ति। अन्येषु वर्णेषु कोऽपि तालव्यः नास्ति। ज ब ग ड द बकारः ओष्ठ्यः, गकारः कण्ठ्यः, डकारः मूर्धन्यः, दकारः दन्त्यः। स्थानसाम्यं केन अस्ति? जकारेण। अतः तालव्यस्य षकारस्य स्थाने जस्त्वे जकारे कृते किं रूपं जातं? सज्ज। सज्ज इति। अस्य धातोः लटि रूपं भवति सज्जति। लिटि ससज्ज, लुटि सज्जिता, लृटि सज्जिष्यति, लोटि सज्जतु, लङि असज्जात्, विधिलिङि सज्जेत, आशीर्लिङि सज्यात्, लुङि असज्जीत, लृङि असज्जिष्यात्। अयम् आत्मनेपदी अपि। अयं धातुः आत्मनेपदे अपि प्रयुज्यते। तथा शास्त्रकृद्भिः व्याख्यातत्वात्। तर्हि आत्मनेपदे रूपाणि भवन्ति लटि सज्जते, लिटि ससज्जे, लुटि सज्जिता, लृटि सज्जिष्यते, लोटि सज्जताम्, लङि असज्जत, विधिलिङि सज्जेत, आशीर्लिङि सज्जिशिष्ट, लुङि असज्जिष्ट, लिङि असज्जिष्यत। गुजि अव्यक्ते शब्दे यदि धातु वर्तते। यदि त्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे गुंज इति रूपं भवति। गुंज धातोः रूपाणि लटि गुंजति, लिटि जुगुंज, लुटि गुंजिता, लृटि गुंजिष्यति, लोटि गुंजतु, लङि अगुंजात, विधिलिङि गुंजेत, आशीर्लिङि गुंज्यात्। अत्र न लोपो न भवति धातुः इदित्वात्। लुङि अगुंजीत, लृङि अगुंजिष्यात्। अव्यक्तः शब्दः भ्रमरादीनां भ्रमराः गुंजन्ति इति प्रयुज्यते कविभिः। भ्रमरस्य गुंजनं प्रसिद्धम्। अग्रे धातुः वर्तते अर्च पूजायां। पूजार्थकः, पूजा सम्मानः, सम्मानार्थकः अर्च धातुः। पूजा देवानाम् अपि भवति, पूजा
सम्मानः जनानां लोकानाम् अपि भवति। ये महान्तो भवन्ति ते पूज्याः भवन्ति। अद्यत्वे ये वक्तारः सन्ति कथासु, एतादृशाः ये कथावाचकाः सन्ति, वक्तारः भवन्ति, मञ्चस्थाः, ते वदन्ति संबोधने प्रातः स्मरणीयाः, अर्चनीयाः, वन्दनीयाः, पूजनीयाः। ये धातवः भवन्ति पूजार्थकाः, तेषां सर्वेषां धातूनां सहैव अनीयर प्रत्ययान्तानां प्रयोगं कुर्वन्ति। हिंदी भाषकाः वा संस्कृत भाषकाः वा, विशेषतः महात्मानो जनाः महात्मनां कृते प्रातस्मरणीय, अर्चनीय, वंदनीय, पूजनीय एवं वदन्ति। अर्च धातोः अनीयरि अर्चनीय इति रूपम्। पूजार्थकः अयं धातुः। अस्य धातोः लटि अर्चति, अर्चतः, अर्चन्ति, अर्चसि, अर्थतः, अर्थथ, अर्चामि, अर्चावः, अर्चामि। लिटि धातोर्द्वित्वे अर्च अर्च पूर्वस्य अभ्यास संज्ञायां हलादिशेषे अर्च अत आदेः इति अकारस्य दीर्घे आ अर्च तस्मात् नुट् द्विहलः इति द्विहल्त्वात् धातोः नुडागमे। आ न अर्च सम्मेलने आनर्च णलि आनर्च, आनर्चतु, आनर्चु, आनर्चिथ, आनर्चथु, आनर्च, आनर्च, आनर्चिव, आनर्चिम। लुटि अर्चिता, अर्चितारौ, अर्चितारः, अर्चितासि, अर्चितास्थः, अर्चितास्थः, अर्चितास्मि, अर्चितास्वः, अर्चितास्मः। दृटे अर्चिष्यति, अर्चिष्यतः, अर्चिष्यन्ति, अर्चिष्यसि, अर्चिष्यतः, अर्चिष्यतः, अर्चिष्यामि, अर्चिष्यावः, अर्चिष्यामः। लोटि अर्चतु, अर्चतात्, अर्चताम्, अर्चन्तु, अर्च, अर्चतात्, अर्चतम्, अर्चत, अर्चानि, अर्चाव, अर्चामः। लङि आर्चत्, आर्चताम्, आर्चन्, आर्चः, आर्चतम्, आर्चत, आर्चम्, आर्चाव, आर्चामः। विधिलिङि अर्चेत, अर्चेताम्, अर्चेयुः, अर्चेः, अर्चेतम्, अर्चेत, अर्चेयम्, अर्चेव, अर्चेम। शीर्लिङि अर्च्यात्, अर्च्यास्ताम्, अर्च्यासु, अर्च्याः, अर्च्यास्तम्, अर्च्यास्तः, अर्च्यासम्, अर्च्यास्व, अर्च्यास्म। लुङि आर्चीत्, आर्चिष्टाम्, आर्चिषु, आर्चीः, आर्चिष्टम्, आर्चिष्ट, आर्चिषम्, आर्चिष्व, आर्चिष्म। दृङि आर्चिष्यत्, आर्चिष्यताम्, आर्चिष्यन्, आर्चिष्यः, आर्चिष्यतम्, आर्चिष्यत, आर्चिष्यम्, आर्चिष्याव, आर्चिष्याम। अग्रे म्लेच्छ अव्यक्ते शब्दे। अव्यक्तः शब्दः इत्यस्य अर्थद्वयम्। अस्फुटः शब्दः इति एकः अर्थः, अपशब्दः गालिप्रदानम् इति अशुद्ध भाषणं वा द्वितीयः अर्थः। अशुद्ध भाषणम् अपि अपशब्द भाषणं, गालिप्रदानम् अपि अपशब्द भाषणम्, अव्यक्त भाषणम्, अस्फुट भाषणम् अपि भवति। भाष्ये उक्तं तस्मान् न म्लेच्छितवै। म्लेच्छ धातुः अस्ति, अस्य रूपम् अस्ति म्लेच्छितवै। लोके कृत्यसंज्ञकः तव्यत् प्रत्ययो भवति, तस्मिन्नेव अर्थे वेदे तवै प्रत्ययः अपि भवति। तवै तव्यत् प्रत्ययस्य अर्थे तवै प्रत्ययः। कृत्यार्थे तवै केन केन्यत्वनः इति सूत्रम् अस्ति। अनेन सूत्रेण कृत्यस्य प्रत्ययस्य अर्थे कृत्यसंज्ञकाः ये प्रत्ययाः सन्ति तव्यत् तव्य अनियर यत् ण्यत् प्रभृतयः
एतेषां प्रत्ययानाम् अर्थे वेदे तवै केन केन्य त्वन् एते प्रत्ययाः भवन्ति। तत्र तवै प्रत्ययः वर्तते म्लेच्छितवै म्लेच्छ धातोः तवै प्रत्यये तस्यार्धातुकत्वात् इडागमे म्लेच्छ ईतवै सम्मेलने म्लेच्छितवै इति रूपम्। एजन्तत्वात् कृण्मेजन्तः इति अव्ययत्वम्। म्लेच्छितवै इत्यस्य अर्थः अपि तत्र कृतः। न म्लेच्छितवै नापभाषितवै। म्लेच्छो हवा एष यदपशब्दः। यह अपशब्दः असाधुः शब्दः स एव म्लेच्छः। यह अपशब्द प्रयोगं करोति स म्लेच्छति। तस्मात् अस्माभिः न म्लेच्छितव्यं न अपभाषितव्यं। तदर्थं व्याकरणम् अध्येतव्यम्। व्याकरणम् अधीत्य म्लेच्छ भाषणात् अपशब्द भाषणात् वयं विरताः भवितुम् अर्हामः। तादृशीं योग्यतां सम्पादयामः व्याकरण पठनेन, येन म्लेच्छ भाषणात् विरन्तुं शक्नुमः। व्याकरणाध्ययन प्रयोजन प्रसंगे उक्तम्। म्लेच्छ धातोः रूपाणि वक्तव्यानि। लटि म्लेच्छति लिटि मिम्लेच्छ। म्लेच्छ इत्यस्य द्वित्वे म्लेच्छ म्लेच्छ पूर्वस्य अभ्यास संज्ञायां मे म्लेच्छ ह्रस्व इति एकारस्य ह्रस्वे एचैक ह्रस्वादेशे इति कारे मी म्लेच्छ नलः अकारेण संयोगे मिम्लेच्छ मिम्लेच्छ मिम्लेच्छतुः मिम्लेच्छुः मिम्लेच्छित मिम्लेच्छतुः मिम्लेच्छ मिम्लेच्छ मिम्लेच्छिव मिम्लेच्छिव। लुटी म्लेच्छिता लिटी म्लेच्छिष्यति लोटी म्लेच्छतु लङि अम्लेच्छत् विधिलिंगी म्लेच्छेत् आशीर्लिंगी म्लेच्छ्यात् लुङि अम्लेच्छित् लिंगी अम्लेच्छिष्यात्। म्लेच्छति मिम्लेच्छ। अग्रे लछ लाचि लक्षणे लक्षणं चिह्नीकरणम् अंकनम्। तयोः अर्थयोः एतौ धातु वर्तेते। लछ धातोः लछ धातौ यः छकारः सः अकारात् परः तस्य छेच इति तुगागमे तकारस्य च्युत्वेन चकारादेशे लच्छ इति भवति। तस्य लटि लच्छति लिटि ललच्छ लुटि लच्छिता दृटि लच्छिष्यति लोटि लच्छतु लङि अलच्छत् विधिलिंगी लच्छेत् आशीर्लिंगी लच्छ्यात् लुङि अलच्छित् लिंगी अलच्छिष्यात्। लाचि इति धातुः इदित् वर्तते। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे यकारे लाञ्छ इति धातुः भवति। तस्य लटि लाङ्क्षति। लाङ्क्षनं कलङ्कयोजनम् अपि भवति। कलङ्कयन्ति जनाः अन्योन्यं तदपि लाङ्छनम् उच्यते। लाङ्क्षति लिटि ललाङ्क्ष लुटि लाङ्क्षिता लिटि लाङ्क्षिष्यति लोटि लाङ्क्षतु लङि अलाङ्क्षत् विधिलिंगी लाङ्क्षेत् आशीर्लिंगी लाङ्क्ष्यात्। इदित्वात् नुमागमः अस्ति अतः तस्य नकारस्य लोपो न भवति। लुङि अलाञ्छित् लिङि अलाञ्छिष्यात्। वाचि इच्छायाम् अयं धातुः प्राचुर्येण प्रयुज्यते। किं वाञ्छति भवान्? वाञ्छति इच्छति इच्छार्थकस्य अस्य प्रयोगः प्रचुरः अस्ति। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे
वाञ्छ धातुः तस्य लटि वाञ्छति लिटि ववाञ्छ लुटि वाञ्छिता लिटि वाञ्छिष्यति लोटि वाञ्छतु लङि अवाञ्छत् विधिलिंगी वांछेत आशीर्लिंगी वांछ्यात लुंगी अवांछित लिंगी अवांछिष्यात् आछि आयामे आयामो दैर्घ्यम पूर्वम उक्तमेव दीर्घीकरणम यदि त्वात्नुमागमे आंछ इति धातुः तस्य लटि आंछति लिटि नुमागमो भवति न वा इत्यस्मिन् विषये मतद्वयं वर्तते तत्र प्रथमं मतम् इदं यत् अत आदेः इत्यत्र तपर्करणं स्वाभाविक ह्रस्व परिग्रहार्थं तेन दीर्घाभावात् न नुट् आंच प्रथमं मतम् इदं धातुः अस्ति आंच तस्मात् लिटि लिटः स्थाने प्रथम पुरुष एकवचने तिपि तिपः स्थाने णलि आंच अ इत्यत्र लिटि धातोरनभ्यासस्य इति धातोर द्वित्वे आंच आंच अ पूर्वस्य अभ्यास संज्ञायाम् हलादि शेषे आ आंच अ आकारस्य ह्रस्वः इति ह्रस्वादेशे अ आंच अ तस्य ह्रस्वस्य आकारस्य अत आदेः इति सूत्रेण दीर्घः भवितुम् अर्हति न वा इत्यत्र विचार्यते यत् अत आदेः इति सूत्रे तपर्करणं कृतम् अस्ति अतः अतः ह्रस्वस्य आकारस्य तस्य तपर्करणस्य फलं किम् अभ्यासे यह दीर्घोपि आकारो भविष्यति तस्य तु ह्रस्वः इति सूत्रेण ह्रस्वादेशः भवति एव अतः अभ्यासे सर्वः अपि अकारः ह्रस्वः एव प्राप्तुं शक्यते दीर्घस्य स्थितिरेव नास्ति यह दीर्घः अस्ति तस्य ह्रस्वः इति सूत्रेण ह्रस्वादेशस्तु भवति एव ह्रस्वादेशे कृते यदा अभ्यासे ह्रस्वः एव अकारः अस्ति तदा अतो आदेः इति सूत्रे तपर्करणस्य प्रयोजनं किम् तपर्करणेन किं भवति भिन्नकालस्य निवृत्तिर्भवति तपरस्तत्कालस्य उच्चार्यमाण समकालस्य विग्रहणं भवति परन्तु अभ्यासे तु ह्रस्वः एव तिष्ठति ह्रस्वः इति सूत्रेण ह्रस्वादेशानन्तरं ह्रस्वः एव प्राप्यते न तु दीर्घः कदाचित् तर्हि तपर्करणं किमर्थम् इति प्रश्नः तस्य प्रश्नस्य उत्तरम् इदं यत् तपर्करणं स्वाभाविक ह्रस्व परिग्रहार्थं तपर्करणस्य प्रयोजनम् इदं यत् अभ्यासे यः स्वाभाविकः एव ह्रस्वः अकारः तस्यैव दीर्घो यथा स्यात् न तु ह्रस्वः इति सूत्रेण कृतस्य ह्रस्वस्य कृत्रिमस्य ह्रस्वस्य अकारस्य दीर्घो भूत् दीर्घो मा भूत् ह्रस्वः इति सूत्रेण आकारस्य स्थाने यः ह्रस्वः आकारः संजातः तस्य ह्रस्वस्य आकारस्य अत आदेः इति सूत्रेण दीर्घाकारः आदेशो मा भूत् इत्यर्थम् अत आदेः इति सूत्रे तपर्करणं कृतं वर्तते अतः तस्मात् कारणात् अत्र अ आंच इत्यत्र यह अभ्यासे अकारः स तु ह्रस्वः इति सूत्रेण ह्रस्व विधानानन्तरम् अस्ति ह्रस्वः प्राक् तु दीर्घ एव आसीत् अतः अस्य अकारस्य अत आदेः इति सूत्रेण दीर्घो भवितुं नार्हति यदा अकारस्य दीर्घः न भवति तदा तस्मान् लुट् द्विहलः इति सूत्रं न प्रवर्तते यतोहि तत् सूत्रं तु अभ्यासस्य अकारस्य दीर्घादेशानन्तरम् एव प्रवर्तते तस्मात् दीर्घीभूतात् आकारात् परस्य
द्विहलः धातुः नुडागमः भवति। यदा अत्र अकारस्य दीर्घः एव न जातः तदा नुडागमोऽपि न भवति। नुडागम अभावे अ आंच इत्यत्र अकारस्य आकारस्य च स्थाने श्रवर्ण दीर्घादेशे आंच अ सम्मेलने आंच इति रूपं भवति इति एकं मतम्। आंच आंचतु आंचुः आंचिता आंचतु आंच आंच आंचिव आंचिम इति एकं मतम्। द्वितीयं मतं किं? तेन दीर्घाभावात् न नुट् इति उक्तम्। अभ्यासस्य आकारस्य यदा दीर्घो न भवति तदा दीर्घाभावात् नुडागमोऽपि न भवति आंच इति रूपं सिद्धम्। द्वितीयं मतम् अस्ति तपरकरणं मुक्सुखार्थम् एव। तपरकरणस्य किमपि विशिष्टं प्रयोजनं नास्ति। मुक्सुखार्थम् उच्चारण सौविध्यार्थं मुक्सुखं भवति अतः आदेः इति कथने। यदि तपरकरणं न स्यात् तर्हि किं रूपं स्यात्? अस्य आदेः अस्यादेः एवं उच्चारणे सुखं न भवति। अतः आदेः इति उच्चारणं सरलम्। अतः मुक्सुखार्थं तपरकरणम् अस्ति। तपरकरणस्य किमपि प्रयोजनम् अत्र नास्ति। यः स्वाभाविकः औपदेशिकः अकारः अभ्यासे तस्यापि दीर्घो भवति। अयश्च आकारस्य स्थाने ह्रस्वः इति सूत्रेण ह्रस्वादेशे कृते ह्रस्वः संजातः अकारः तस्यापि दीर्घादेशो भवत्येव। अतः अस्मिन् पक्षे आ इत्यस्य स्थाने ह्रस्वः इति सूत्रेण ह्रस्वादेशे कृते यः ह्रस्वः अकारः तस्यापि अत आदेः इति सूत्रेण दीर्घो भवति। दीर्घानन्तरं द्विहल् धातुः वर्तते आंच अतः तस्य नुडागमो भवति। तन्नुडागमे कृते आ न आंच सम्मेलने आनांच इति रूपं भवति इति मतभेदेन रूपद्वयं साध्यते। आनांच आनांचतु आनांचु आनांचिता आनांचतु आनांच आनांच आनांचिव आनांचिम। लुटि आंचिता लृटि आंचिष्यति लोटि आंचतु लङि आंचत्। आडागमे द्वयोः आकारयोः वृद्धौ आकारे एकादेशे आंचत्। विधिलिङि आंचेत् आशीर्लिङि आंच्यात् लुङि आंचेत् लृङि आंचिष्यात्। अन्येषां धातूनां रूपाणि अग्रिमे पाठे वक्ष्यन्ते। अद्य अत्रैव पाठविरामो विधेयः। ओम शान्ति शान्ति शान्ति।